नमस्काराः सुहृदः सिद्धान्तकौमुद्याः तिङन्तप्रकरणान्तर्गते अदादिप्रकरणपाठे अद्य षट्चत्वारिंशदधिकद्विशततमः पाठः प्रारभ्यते। विगते पाठे इङ् अध्ययने इति धातोः लृट् लकारपर्यन्तं रूपाणि उक्तानि। ततः अग्रे लोट लकारम् आरभ्य अन्येषु अवशिष्टेषु लकारेषु रूपं दर्शयितुं प्रयत्यते। प्रथमं लोटि लकारे इङ् धातुः ङित्वात् आत्मनेपदी वर्तते। अतः इङ् धातोः लोटि प्रथम पुरुषैकवचने तादेशे इ त शपि शपोलुकि टेः एत्वे त इत्यत्र अकारस्य एकारः इ ते इति रूपम् अधि इते सवर्ण दीर्घे अधीते इति लट्वत् रूपं साधितं। तदनन्तरं लोट् प्रयुक्तः विशेषः कः आमेतः एकारस्य आमादेशः त्रिष्वपि वचनेषु लटि रूपाणि भवन्ति अधीते अधीयाते अधीयते लोटि भवन्ति अधीताम् अधीयाताम् अधीयताम्। यथा लटि प्रक्रिया सेव प्रक्रिया लोटि वर्तते। लटि अधीयाते अधीयते इति रूपे साधिते एव तद्वदेव अत्रापि रूपं साधयित्वा पश्चात् एकारस्य आमादेशो विधीयते। मध्यम पुरुषे से इत्यस्य एकारस्य वादेशो भवति। व इति आदेशः सभाभ्यां वामौ अधीष्व इति रूपम्। द्विवचने अधीयाथां बहुवचने एकारस्य द्वे इत्यस्य वकारात् परस्य अमादेशो भवति। तेन रूपं भवति अधीध्वम्। मध्यम पुरुषेपि रूपाणि साधयित्वा दर्शितानि। अग्रे उत्तम पुरुषे इङ् धातोः लोटि लोटः स्थाने उत्तम पुरुषैकवचने इति अनुबन्धलोपे किं रूपं जातम् इ धातुः अपि इः प्रत्ययः अपि इः। शपि शपोलुकि इतः इकारस्य टेरेत्वे टित आत्मनेपदानां टेरे इकारस्य स्थाने एकारः किं रूपं जातम् इ ए एकारस्य एत ऐ इति ऐकारादेशः इ ऐ आडागमः केन सूत्रेण भवति आडागमः वदन्तु। लोटि लकारे आडुत्तमस्य पिच्च सपिदपि भवति पित्वात् ङित्वं न भवति। अतः तस्मिन् परे गुणोपि भवति। आडागमे कृते किं रूपं जातम् आ ऐ आटश्च इति वृद्धौ किं रूपं जातम् ऐ पूर्वं धातुः अस्ति इः इ ऐ इति रूपं जातम्। ऐ इति प्रत्ययः इ इति धातुः। प्रत्ययः आसीत् इट् इकारः तस्य एत्वम् एकारः पुनः ऐत्वम् ऐकारः आडागमः आ ऐ वृद्धौ ऐ इति प्रत्ययः। धातुः अस्ति इ उपसर्गः अस्ति अधि। इङ् धातुः नित्यम् अधिपूर्वो भवति। अधि इति उपसर्गयोगे किं रूपम् अस्ति अधि इ ऐ। अत्र अधि इति उपसर्गस्य इकारस्य
धातोश्च इकारस्य द्वयोः स्थाने सवर्णदीर्घः अपि प्राप्तः किंच आटः पित्वात् पिति परे धातोः इकारस्य गुणोऽपि प्राप्तः सार्वधातु कार्धातुकयोः अत्र किं स्यात् पूर्वं दीर्घो वा स्यात् धातोः इकारस्य गुणो वा स्यात् यदि पूर्वं सवर्ण दीर्घः स्यात् तर्हि किं रूपं स्यात् अधि ऐ तदनन्तरं यदि ईकारस्य धातुबुद्ध्या पूर्वान्तवत्वेन नहीं परादिवत्वेन परः स्थानी धातुः इकारः तस्य उपसर्गस्य इकारेण सह एकादेशः ईकारः तत्र परादिवद् भावेन ईकारे धातुबुद्धिः तस्य धातोः ईकारस्य गुणे एकारे अयादेशे किं रूपं सिद्ध्येत् वदन्तु अधि ऐ इकारस्य गुणः एकारः अधे ऐ एकारस्य अयादेशः अधय ऐ किं रूपं जातम् अधयै अनिष्टमिदं रूपम् अतः इष्टरूप सिद्धिः कथं स्यात् तत्र उच्यते ग्रन्थे अध्ययै इति रूपं प्रदर्श्य इष्टं रूपम् अस्ति अध्ययै अस्य रूपस्य सिद्धिः कथं यदि पूर्वं दीर्घः स्यात् पश्चात् गुणः क्रियेत तर्हि तु अधयै इति अनिष्टरूपापत्तिः इष्टं रूपम् अस्ति अध्ययै एतस्य सिद्धिः कथं भवति तत्र उच्यते गुणायादेशयोः कृतयोः पूर्वं सवर्ण दीर्घो न भवति अपि तु पूर्वं धातोः इकारस्य गुणो भवति इकारस्य एकारः अग्रे प्रत्ययः अस्ति ऐ ऐ एकारस्य अयादेशः अय ऐ अयै तत्र अधि इति उपसर्गयोगे अधि अयै अधि इति इकारस्य अकारे परे यण् भवति यणि कृते रूपं सिद्धम् अध्ययै इयं प्रक्रिया कथं पूर्वम् अन्तरङ्गत्वात् गुणः कस्मान्न भवति यदि दीर्घः कस्मान्न भवति दीर्घेण भवितव्यं दीर्घं बाधित्वा पूर्वं गुणः कथं भवति तत्र कारणं दीयते गुणायादेशयोः कृतयोः उपसर्गस्य यण् अस्याः पंक्तेः आशयः इत्थं वर्तते पूर्वं धातुः साधनेन युज्यते पश्चात् उपसर्गेण इति पक्षः वर्तते पक्षान्तरम् अपि अस्ति पूर्वं धातुः उपसर्गेण युज्यते पश्चात् पूर्वं धातुः उपसर्गेण युज्यते पश्चात् साधनेन उभौ अपि पक्षौ शुट्कात् पूर्वः इति सूत्रे भगवता भाष्यकारेण उपस्थापितौ वर्तेते तत्र कः पक्षः आश्रयणीयः पूर्वं धातुः साधनेन युज्यते साधनेन कारकप्रयुक्तेन कार्येण कारकबोधक प्रत्यय प्रयुक्तेन कार्येण पूर्वं धातुः युज्यते अर्थात धातोः लकारे लकारस्य स्थाने तिङि प्रत्यये तत् प्रयुक्तं यत् कार्यं पूर्वं कर्तव्यं तदनन्तरं कारक प्रयुक्त प्रत्यय कार्ये संजाते सति संपन्ने सति अनन्तरम् उपसर्गयोगः कर्तव्यः अनया रीत्या इङ् धातोः
पूर्वम लोटी लकारे उत्तम पुरुषैक वचने इडादेशे इटः इकारस्य एत्वे आडागमे आटश्च इति वृद्धौ ई ऐ इत्यत्र आटः पित्वात् इकारस्य प्रथमं गुणः कर्तव्यः। अत्र उपसर्गयोगाभावात् सवर्ण दीर्घस्य प्राप्तिर्नास्ति। प्रथमं गुणः कर्तव्यः इकारस्य एकारः तस्य अयादेशोऽपि कर्तव्यः। अयादेशे कृते रूपं जातम् अयै तदनन्तरम् अधि इति उपसर्गयोगे अधि अयै यणि कृते अध्ययै इति इष्टं रूपं सिद्धम्। तदेव लिखितं गुणायादेशयोः कृतयोः पश्चात् अयै इत्यत्र उपसर्गयोगे उपसर्गस्य यण्। परन्तु पूर्वं धातुः उपसर्गेण युज्यते पश्चात् साधनेन अयमपि पक्षो वर्तते। अध्ययै इति रूपं साधितं कस्मिन् पक्षे? पूर्वं धातुः साधनेन युज्यते पश्चात् उपसर्गेण। इत्यस्मिन् पक्षे यद्यपि अध्ययै इति इष्टं रूपं साधितं परन्तु द्वितीयः अपि पक्षः वर्तते तत्रैव सूत्रे। कः पक्षः? पूर्वं धातुः उपसर्गेण युज्यते पश्चात् साधनेन। साधनं कारकं तत्प्रयुक्तः यः प्रत्ययः तत्प्रयुक्तं यत् कार्यं तत्पश्चात् भवति। धातोः उपसर्गयोगः एव पूर्वं भवति। तदा तु इङ् धातुना सह अधि इति उपसर्गयोगे अधि इ इत्यस्मात् लोटि इडादेशे इकारस्य एकारे आडागमे आटश्च इति वृद्धौ अधि इ ऐ इत्यत्र पूर्वं सवर्ण दीर्घेण भाव्यम् अंतरंगत्वात्। तो सवर्ण दीर्घे कृते अधि ऐ अनन्तरं गुणे कृते एकारे अयादेशे किं रूपं जायेत? अधयै तत्तु अनिष्टम्। अस्य अनिष्टरूपस्य वारणं कथं भविष्यति? अध्ययै इति इष्टरूपस्य सिद्धिः कथं भविष्यति? तत्रापि समाधीयते अग्रे। किमुक्तं? पूर्वं धातुरुपसर्गेण इति दर्शने अंतरंगत्वात् पूर्वं सवर्ण दीर्घः प्राप्तः। एतावत् पर्यन्तं शंका जाता। पूर्वं धातुः उपसर्गेण युज्यते पश्चात् साधनेन। अस्मिन् पक्षे तु अधि इ ऐ इत्यत्र गुणं बाधित्वा अंतरंगत्वात् उपसर्गस्य इकारस्य धातोश्च इकारस्य सवर्ण दीर्घः प्राप्तः। तेनैव भाव्यं सवर्ण दीर्घेन। तो पूर्वं सवर्ण दीर्घे कृते अधयै इति अनिष्टं रूपम् आपद्यते। अध्ययै इति इष्टरूप सिद्धिः कथं? तो एतावत् पर्यन्तं शंका अस्ति। पूर्वं धातुरुपसर्गेण इति दर्शने अंतरंगत्वात् पूर्वं सवर्ण दीर्घः प्राप्तः। तस्य समाधानम् अग्रे लिख्यते। किन्तु पूर्वं प्राप्तोपि सवर्ण दीर्घो न भवति। अंतरंगत्वेपि पूर्वं सवर्ण दीर्घो न भवति। कस्मात् कारणात् न भवति? तत्र उच्यते णेरध्ययने वृत्तम् इति निर्देशान् न भवति। भगवतः पाणिनेः सूत्रमस्ति णेरध्ययने वृत्तम्। अत्र अध्ययने इति यत् पदं तत्र अयमेव अधिपूर्वकः इङ् धातुः वर्तते। यदि अधिपूर्वकात् इङ् धातोः ल्युटि लकारे अनुबन्धलोपे युवोरणाकौ इत्यनेन यु इत्यस्य स्थाने अनादेशे किं रूपं जायते? अधि इ अन। तो अत्रापि अधि इ इति इकारयोः सवर्ण दीर्घः प्राप्तः।
अने प्रत्यये परे धातोः इकारस्य गुणोपि प्राप्तः। तो यदि अंतरंगत्वात् पूर्वं सवर्ण दीर्घः क्रियते तर्हि किं भवति? अधि अन। तदनन्तरम् अने परे ईकारस्य गुणे एकारे अयादेशे किं रूपं जायते? अधयन। तस्मात् सप्तम एकवचने अधयनम इति रूपं स्यात्। किंतु भगवता पाणिनिना अधयने इति न सूत्रितं, णेरधयने वृत्तम इति न सूत्रितं। किं सूत्रितं? णेरध्ययने। तेन किं सिद्ध्यति? यत् अंतरंगत्वात् पूर्वं प्राप्तः अपि सवर्ण दीर्घः न भवति, अपितु पूर्वं गुण एव भवति। पूर्वं गुणे कृते अन प्रत्यये परे इकारस्य गुणे एकारे अयादेशे अयन, तत्र अधि अयन यणि कृते अध्ययन इति प्रातिपदिकं सिद्धं। तस्मात् सौ अध्ययनं नौ अध्ययने इति रूपं सिद्धम्। अध्ययने इति भगवत सूत्रकार कृत प्रयोगेण बोध्यते ज्ञाप्यते यत् अत्र अंतरंगत्वेपि सवर्ण दीर्घः पूर्वं न भवति, अपितु पूर्वं धातोर गुणः एव भवति, पश्चात् सवर्ण दीर्घो भवति। अतः पूर्वं धातुर उपसर्गेण युज्यते इति पक्षेपि एतादृशी एव स्थितिः। पूर्वं गुणः अयादेशः, तदनन्तरं सवर्ण दीर्घः। अत्र अध्ययन पदे अध्ययै इत्यत्र तु अधि अयै यणादेशः अध्ययै। पक्षद्वयेपि अध्ययै इत्येव प्रयोगः सिद्धः। उत्तम पुरुषैकवचने अध्ययै, एवमेव द्विवचने किं रूपं भविष्यति? वदन्तु। तत्रापि प्रक्रियां स्मरन्तु। इ धातोः लोटि उत्तम पुरुष द्विवचने बहि प्रत्यये, बहुवचने महि प्रत्यये इवहि इमहि। प्रक्रियां स्मरन्तु। शपि शपोलुकि किं रूपम् अस्ति? इवहि इमहि। वहेः महेः इकारस्य एत्वम्, इवहे इमहे। आडुत्तमस्य पिच इति आडागमः। इ आवहे आमहे। आटः पित्वात् इकारस्य गुणः कः? इकारस्य गुणः एकारः। त एवहे एमहे एकारस्य ऐत्वम् एत ऐ। त एवहै एमहै। तत्र अधि इति उपसर्गयोगे अधि एवहै एमहै। किं रूपं जातम्? किं रूपं जातम्? आडागमे आटश्च इति वृद्धिर्भवति आकारस्य इकारस्य च। ऐवहे ऐवहै ऐमहै। अधि ऐवहै ऐमहै अध्यैवहै अध्यैमहै। अध्ययी अध्यैवहै अध्यैमहै। आटः पित्वात् धातोः इकारस्य किं भवति? गुणो भवति। इकारस्य गुणः एकारः। एकारस्य अयादेशः। त अध्ययावहै अध्ययामहै। इयं प्रक्रिया। अध्ययै अध्ययावहै अध्ययामहै। प्रक्रिया स्मरणीया। वहेश्च महेश्च आडागमे आटः पित्वात् धातोः इकारस्य गुणे एकारे। एकारे एकारस्य अयादेशे अयावहै अयामहै इत्यत्र अधि इति उपसर्गयोगे यणि अध्ययावहै अध्ययामहै। एवं च लोटि लकारे सर्वाणि रूपाणि जातानि। कानि तानि? अधीताम् अधीयाताम् अधीयताम् अधीष्व
अधीयाथाम अधीध्वम अध्ययै अध्ययावहै अध्ययामहै। कथम अध्यये अध्ययावहै अध्ययामहै है उत्तम पुरुषीय रूपेषु प्रयोगेषु येषु पूर्वं दीर्घो न भवति इति समाधानं लिखितम्। अग्रे अध्ययित इति रूपं लङि लकारे दर्शितम्। अत्र तु प्रक्रिया सरलैव विद्यते। इङ् धातोः लङि लङः स्थाने प्रथम पुरुषैकवचने तादेशे इत लुङ् लङ् लिङ् छोटुदात्तः इति प्राप्तम् अडागमं बाधित्वा आडजादीनाम् इति आडागमः। आ इ त शपि शपो लुकि आ इ त इत्यत्र आटश्च इति आकारस्य इकारस्य च वृद्धिः ऐकारः। तो किं रूपं जातम् ऐत। तङङ्गित्वात् इकारस्य गुणस्तु न भवति। ऐत इत्यत्र अधि इति उपसर्गयोगे अधि ऐत यणि अध्ययित इति रूपं सिद्धम्। आतामि द्विवचने बहुवचने झे झकारस्य अदादेशे इ आताम इ अत इत्यत्र शपि शपो लुकि कृते आडागमे आ किम अग्रे आ इ आताम आ इ अत। अत्र किं भवति आ इ आताम आ इ अत इत्यत्र धातोः गुणस्तु न भवति प्रत्ययसंज्ञित्वात्। तर्हि किं भवति इयङ् आदेशो भवति। इयङ् आदेशे किं रूपं जातम् आ इय आताम आ इय अत। आटश्च इति आकारस्य इकारस्य च वृद्धिः किं रूपं जातम् अय्याताम अय्यत। अधि इति उपसर्गयोगे यणि किं रूपम् अध्यय्याताम अध्यय्यत। एवमेव यथा प्रथम पुरुषैकवचने अध्ययित तथा मध्यम पुरुषैकवचने थासि अध्ययिताः। यथा प्रथम पुरुष द्विवचने अध्यय्याताम तथैव मध्यम पुरुष द्विवचने अध्यय्याथाम। बहुवचने तु अध्ययिध्वम्। उत्तम पुरुषैकवचने इति अध्ययी। इङ् धातोः लङि लकारे उत्तम पुरुषैकवचने इति इ शपि शपो लुकि। अत्र तु प्रत्ययस्य टेः एत्वं न भवति। ङित् लकारो वर्तते तित्सु लकारेषु भवति। इ इति वर्तते। इकारे प्रत्यये परे धातोः इकारस्य इयङ् भवति। इय इ सम्मेलने इ आडागमे आ इ आटश्च इति वृद्धौ ऐ अधि इति उपसर्गयोगे अधि ऐ यणि अध्ययी। द्विवचने बहुवचने अध्ययवहि अध्ययमहि। एवं च लङि रूपाणि भवन्ति अध्ययित अध्यय्याताम अध्यय्यत अध्ययिताः अध्यय्याथाम अध्ययिध्वम् अध्ययी अध्ययवहि अध्ययमहि। अग्रे विधिलिङि। विधिलिङि प्रत्ययस्य स्युडागमो भवति। तकार थकारयोः सुडागमोपि भवति। तयोः सकारयोः लिङ्गः सलोपोऽनन्त्यस्य इति लोपो भवति। त आगमे ईय इति अवशिष्टं। तस्य यकारस्य तकारे थकारे धकारे वा वलि परे लोपो भवति। यत् आगमे किम् अवशिष्टम् ईकारः। अग्रे अस्ति प्रत्ययः। प्रत्ययः अस्ति प्रथम पुरुषैकवचने त ईत इति वर्तते। धातुः अस्ति इ ईत। धातोः इकारस्य इयङ् आदेशः इय ईत ईत। अधि इति उपसर्गयोगे अधि ईत। सवर्ण दीर्घे अधे उपसर्गस्य इकारस्य धातोश्च इकारस्य
सवर्ण दीर्घे कृते किम रूपम जातम अधीयीत अधीयीयाताम आतामी यह यकारस्य लोपो न भवति सम्मेलनं भवति अधीयीत अधीयीयाताम अधीयीरन् अधीयीथा अधीयीयाथाम अधीयीध्वम अधीयीय अधीयीवहि अधीमहि। अग्रे आशीर्लिंगी किम् आशीर्लिंगः रूपाणि वक्तव्यानि आशीर्लिंगी तत्रापि स्युडागमो भवति तकार थकारयोः सुडागमो भवति अत्र सकारयोः लोपो न भवति तर्हि प्रथम पुरुषैक्यवचने ई धातोः आशीर्लिंगी तौ प्रत्यये स्युडागमे सुडागमे स्यूटः यकारस्य सकारे परे लोपे लोपो व्योर्बलि इति किं रूपं जातम् इ सि स त इ सिस्त अत्र प्रत्ययस्य ङित्वं नास्ति सार्वधातुकमपि इत्यनेन पिद्भिन्नस्य सार्वधातुकस्य ङिद्वद् भावो भवति। अयं तु आशीर्लिङ्गः आदेशः आर्धातुकसंज्ञकः वर्तते लिङ्गाशिषि आशिषि लिङ्गस्तिङ् आर्धातुकसंज्ञकः स्यात् अतः ङित्वाभावात् अत्र धातोः इकारस्य गुणो भवति इकारस्य गुणः एकारः ए सि स त सकारयोः द्वयोरपि आदेशप्रत्ययोः इति षत्वे षकारयोगे तकारस्य ष्टुत्वे रूपं जातम् एशिष्ट अधि इति उपसर्गयोगे अधि एशिष्ट यणि अध्येशिष्ट अध्येशीयास्ताम् अध्येशीरन् अध्येशिष्ठा अध्येशीयास्थाम् अध्येशीढ्वम् अध्येशीय अध्येशीवहि अध्येशीमहि एतानि रूपाणि आशीर्लिङ्गि। लुङः प्रक्रिया अग्रिमे पाठे वक्ष्यते अत्रैव भवतु पाठविरामः। ओम शान्ति शान्ति शान्तिः।